ఓం నమ శివాయ శివుని యొక్క ఈ అష్టకాన్ని విన్నవారికి అపమృత్యుభయం పోతుంది ఈ అష్టకాన్ని నిత్యం పఠించిన వారికి కష్టాలనేవి దరిచేరవు మరియు శత్రునాశనం జరుగుతుంది శివుని యొక్క ఈ అష్టకాన్ని సాయం సంధ్యా వేళల్లో సోమవారం మహాశివరాత్రి పర్వదినాల్లో చదవడం వల్ల చాలా ఉత్తమ ఫలితాలు ఇస్తుంది ఈ అష్టకాన్ని నిత్యం పఠించడం వల్ల ఆరోగ్యం ఐశ్వర్యం ధనాభివృద్ధి కలుగుతుంది ఏ కార్యం తలపెట్టినా శివానుగ్రహం వల్ల విజయవంతమవుతుంది భక్తి శ్రద్ధలతో ఈ అష్టకాన్ని నిత్యం పఠించిన వారికి స్వామి అనుగ్రహం ఎల్లప్పుడూ మీపై ఉంటుంది चन्द्रशेखर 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 रक्षमाम् रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं सिञ्जिनीकृतपन्नगीश्वरमच्युतानलसायकम् क्षिप्रधत्ता पुरत्रयं त्रिदिशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः धपदाम्बुजद्वयशोभितम् फाललोचनजातपावकदग्धमन्मत विग्रहम् भवनाशनम् भवमव्ययम् चन्द्रशेखरमाश्रये मम किम् करिष्यति वै यमः मत्तवारणमुख्यचर्मकृतोत्तरीय मनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्ग्रिसरोरुहम् चन्द्रशेखरमाश्रये मम किम् करिष्यति वै यमः यक्षराजशकं शुभगक्षहरं भुजङ्गविभूषणम् शैलराजशुता परिष्कृतचारुवामकळेभरम् क्ष्वीलनीलघणम् परश्वतधारिणम् मृगधारिणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः यमः कुण्डलीकृतकुण्डलीश्वरकुण्डलम् वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवम् भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भीषजम्भवरोगिणामखिलापदामपहरिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलागसङ्गनिवर्हणम् चन्द्रशेखरमा श्रयी मम किं करिष्यति वै यमः बद्धवत्सलमर्चितम् निधिमक्षयम् हरिधम्बरम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारि चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मृत्युभीतमृकण्डुसूनुकृतस्तवम् शिवसन्निधौ यत्र कुत्र च यः पटेन्नः तस्य मृत्युभयं भवेत् पूर्णमायुरारोगतामखिला చంద్రశేఖరే తదాది ముక్తి ఇది శ్రీ చంద్రశేఖరాష్టకం సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి